नमस्ते प्रिय प्रेक्षकाः। अत्र अहं मेल्पत्तूर् नारायणभट्टपादस्य श्रीमन्नारायणीयस्य अष्टाङ्गयोगः तत्प्रकारश्च इति चतुर्थदशकस्य 11तमः श्लोकः पठामि। अग्निवासरवलर्च्छपक्षगैः उत्तरायणजुषा च दैवतैः प्राविदोरिविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते। अथ पदच्छेदः। अग्निवासरवलर्च्छपक्षगैः उत्तरायणजुषा च दैवतैः प्राविदो रविपदं भवत्परः मोदवान् ध्रुवमपान्तम् ईयते। अथ अन्वयः। भवत्परः अग्निवासरवलर्च्छपक्षगैः उत्तरायणजुषा च दैवतैः रविपदं प्रापितः मोदवान् ध्रुवपदान्तम् ईयते। अथ सारांशः। भवति आसक्तः योगी अग्नेः दिवसस्य शुक्लपक्षस्य उत्तरायणकालस्य च अधिपानां देवतानां साहाय्येन सूर्यलोकं प्राप्य देवभोगानि आस्वाद्य ततः परं ध्रुवपदं प्राप्नोति च। धन्यवादः।